षड्विंशः सर्गः प्राणत्यागसम्प्रधारणम् प्रसक्ताश्रुमुखीत्वेवम् ब्रुवन्ती जनकात्मजा अधोमुखमुखी बाला विलप्तुमुपचक्रमे उन्मत्तेव प्रमत्तेव भ्रान्तचित्तेव शोचति उपावृत्ता किशोरीव विवेष्टन्ती महीतले राघवस्य प्रमत्तस्य रक्षसा कामरूपिणा रावणेन प्रमत्याहम् आनीता क्रोशती बलात् राक्षसी वशमापन्ना वत्स्यमाना सुदारुणम् चिन्तयन्ती सुदुःखार्ता नाहम् जीवितुमुत्सहे न हि मे जीवितेनार्थो नैवार्थैर्न च भूषणैः वसन्त्या राक्षसी मध्ये विना रामम् महारथम् अश्मसारमिदम् नूनम् अथवाप्यजरामरम् हृदयम् मम येनेदम् न दुःखेनावशीर्यते धिङ्माम् अनार्यामसतीम् याहम् तेन विना कृता मुहूर्तमपि रक्षामि जीवितम् पापजीविता का च मे जीविते श्रद्धा सुखे वा तम् प्रियम् विना भर्तारम् सागरान्ताय वसुधाया प्रियम् वदम् भिद्यताम् भक्ष्यताम् वापि शरीरम् विसृजाम्यहम् न चाप्यहम् चिरम् दुःखम् सहेयम् प्रियवर्जिता चरणेनापि सव्येन न रावणम् किम् पुनरहम् कामेयम् विगर्हितम् प्रत्याख्यानम् न जानाति नात्मनम् नात्मनः कुलम् यो नृशंसस्वभावेन माम् प्रार्थयितुमिच्छति छिन्ना भिन्ना प्रभिन्ना वा दीप्ता वाग्नौ प्रदीपिता रावणम् नोपतिष्ठेयम् किम् प्रलापेन वश्चिरम् ख्यातप्राज्ञकृतज्ञश्च सानुकोशश्च राघवः सद्वृत्तो निरनुक्रोशः शङ्के मद्भाग्यसंशयात् राक्षसानाम् जनस्थाने सहस्राणि 14 येनैकेन निरस्तानि समाम् किम् नाभिपद्यते निरुद्धा रावणेनाहम् अल्पवीर्येण रक्षसा समर्थः खलु मे भर्ता रावणम् हन्तुमाहवे विराधो दण्डकारण्ये येन राक्षसपुङ्गवः रणे रामेण निहतः समाम् किम् नाभिपद्यते कामम् मध्ये समुद्रस्य लङ्केयम् दुष्प्रदर्शना न तु राघवबाणानाम् गतिरोधीह विद्यते किन्नु तत्कारणम् येन रामो दृढपराक्रमः रक्षसापहृताम् भार्याम् इष्टाम् नाभ्यवपद्यते इहस्ताम् माम् न जानीते शङ्के लक्ष्मणपूर्वजः जानन्नपि हि तेजस्वी धर्षणम् मर्शयिष्यति कृतेति योऽधिगत्वा माम् राघवाय निवेदयेत् गृध्रराजोऽपि सरणे रावणेन निपातितः कृतम् कर्म महत्तेन माम् तथाभ्यवपद्यता तिष्ठता रावणद्वन्द्वे वृद्धेनापि जटायुषा यदि मामिह जानीयात् वर्तमानाम् स राघवः अद्य बाणैरभिक्रुद्धः कुर्याल्लोकमराक्षसम् विधमेच्च पुरीम् लङ्काम् शोषयेच्च महोदधिम् रावणस्य च नीचस्य कीर्तिम् नाम च नाशयेत् ततो निहतनाथानाम् राक्षसीनाम् गृहे गृहे यथाहमेवम् रुदति तथा भूयो न संशयः अन्विष्य रक्षसाम् लङ्काम् कुर्याद्रामः स लक्ष्मणः न हि ताभ्याम् रिपुर्दृष्टो मुहूर्तमपि जीवति चिदाधूमाकुलपथा गृध्रमण्डलसङ्कुला अचिरेण तु लङ्केयम् श्मशानसदृशी भवेत् अचिरेणैव कालेन प्राप्स्याम्येव मनोरथम् दुष्प्रस्थानोऽयमा भाति सर्वेषाम् वो विपर्ययः यादृशानीह दृश्यन्ते लङ्कायामशुभानि वै अचिरेणैव कालेन भविष्यति हतप्रभा नूनम् लङ्का हते पापे रावणे राक्षसाधमे शोषम् यास्यति दुर्धर्षा प्रमदा विधवा यथा
पुण्योत्सवसमुत्था च नष्टभर्त्री स राक्षसी भविष्यति पुरी लङ्का नष्टभर्त्री यथाङ्गना नूनं राक्षसकन्यानां रुदन्तीनां गृहे गृहे श्रोष्यामि न चिरादेव दुःखार्तानाम् इह ध्वनिम् सान्धकारा हतद्योता हतराक्षसपुङ्गवा भविष्यति पुरी लङ्का निर्दग्धा रामसायकैः यदि नाम स शूरो माम् रामो रक्तान्तलोचनः जानीयाद्वर्तमानां हि रावणस्य निवेशने अनेन तु नृशंसेन रावणेनाधमेन मे समयो यस्तु निर्दिष्टः तस्य कालोऽयमागतः स च मे विहितो मृत्युः अस्मिन् दुष्टेन वर्तते अकार्यं येन जानन्ति नैरृताः पापकारिणः अधर्मात्तु महोत्पातो भविष्यति हि साम्प्रतम् नैते धर्मं विजानन्ति राक्षसाः पिशिताशनाः ध्रुवं मां प्रातराशार्थे राक्षसः कल्पयिष्यति साहं कथं चरिष्यामि तं विना प्रियदर्शनम् रामं रक्तान्तनयनम् अपश्यन्ती सुदुःखिता यदि कश्चित् प्रदाता मे विषस्याद्य भवेदिह क्षिप्रं वैवस्वतं देवं पश्येयं पतिना विना नाजानाज्जीवतीं रामः स मां लक्ष्मणपूर्वजः जानन्तौ तु नुकर्यातां नोर्व्यां हि मम मार्गणम् नूनं ममैव शोकेन स वीरो लक्ष्मणाग्रजः देवलोकमितो यातः त्यक्त्वा देहं महीतले धन्या देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः मम पश्यन्ति ये नाथं रामं राजीवलोचनम् अथवा न हि तस्यार्थो धर्मकामस्य धीमतः मया रामस्य राजर्षेः भार्यया परमात्मनः दृश्यमाने भवेत् प्रीतिः सौहृदं नास्त्यपश्यतः नाशयन्ति कृतघ्नास्तु न रामो नाशयिष्यति किं नु मे न गुणाः केचित् किं वा भाग्यक्षयो मम याहं सीदामि रामेण हीनामुख्येन भामिनी श्रेयो मे जीवितान्मर्तुं विहीनाया महात्मनः रामादक्लिष्टचरित्रात् शूराच्छत्रुनिबर्हणात् अथवान्यस्तशस्त्रौ तौ वने मूलफलाशिनौ भ्रातरौ हि नरश्रेष्ठौ संवृत्तौ वनगोचरौ अथवा राक्षसेन्द्रेण रावणेन दुरात्मना छद्मना साधितौ शूरौ भ्रातरौ रामलक्ष्मणौ साहमेवं गते काले मर्तुमिच्छामि सर्वथा न च मे विहितो मृत्युः अस्मिन् दुःखेऽपि वर्तति धन्याः खलु महात्मानो मुनयस्त्यक्तकिल्बिषाः जितात्मनो महाभागा येषां नस्तप्रिया प्रिये प्रियान्न सम्भवेद्दुःखम् अप्रियान्नाधिकं भयम् ताभ्यां हि ये वियुज्यन्ते नमस्तेषां महात्मनां साहं त्यक्ता प्रियार्हेण रामेण विदितात्मना प्राणां त्यक्ष्यामि पापस्य रावणस्य गतावशम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे प्राणत्याग सम्प्रधारणं नाम 26 सर्गः।